देवाचमेदिनीम्। ॐ भूर्भुवस्वः वरुणाय नमः। भूर्भुवस्वः आदित्यादि नवग्रहे नमः। आदित्यादि नवग्रह आवाहयामि अत्रागत्य। ॐ भूर्भुवस्वः इन्द्रादि दशदिवपायभ्यो नमः। इन्द्रादि दशदिवपायभ्यो आवाहयामि। इन्द्रादि दशदिवपायभ्यो अत्रागत्य। ॐ भूर्भुवस्वः ब्राह्मणदेवताय नमः। ब्राह्मणदेवता आवाहयामि। ओम गणपते दिव्य स्वाहा, उदय दिव्य स्वाहा, देव दिव्य स्वाहा, इंद्र दिव्य स्वाहा, ग्राम देवता दिव्य स्वाहा, गणपति दीपं स्वाहा, दीपं स्वाहा, दीपं स्वाहा रख दीपांत सिन्धु सागर निम्नगाः मुखौ च सागरा सप्त। ओम अग्निदेवताभ्यो नमः। अग्निदेवताभ्यो आवाहयामि। अग्निदेवताभ्यो पूजा गुणित अग्निदेवताभ्यो आसने आसन नमः पकाउछु। ओम गोटा गोटा पकाउँदा। ओम अग्निदेवताभ्यो पादे पादासन नमः। शिरसे अर्घ्य स्वाहा। अग्निदेवताभ्यो नमः। अग्निदेवताभ्यो नमः नमः। ओम ओम प्राणाय स्वापनाय स्वाग्नाय समनाय स्वाहा नैवेद्यतम कस्तरमसि स्वाहा नैवेद्यतम पिधानमसि स्वाहा ताम्रकं नमः। सर्वदाय अक्षत समर्पयामि समर्पयामि पुनराष्टमि नमो नमः। स्वाहा इदं ॐ भुवः स्वाहा इदं भुवः। ॐ भूर्भुवः स्वः स्वाहा इदं भूर्भुवः स्वः। ଅଗ୍ନିକା ଗଡ଼ରୁଦ୍ର ବରାହ ଦକ୍ଷିଣ ପାନ୍ତୁ ଉତ୍ତରେ ଉଦୟ ଗୋବର୍ଦ୍ଧନ ରଖେ ଅଧସ୍ଥାନ ଡାଣ କରେ ରକ୍ଷେ ଏବଂ ଉପେନ୍ଦ୍ର ଆଚାର୍ଯ୍ୟ ଋଗ୍ବେଦ ପାନ୍ତୁ ଚୈତନ୍ୟ ରୂପିଣୀ ସନ୍ଦାସିଂ ଇଦଂ ଗଣପତୟେ। ଓಂ ଗଣନାତ୍ୱା ପକେଇକି ନମସ୍କାର କର। ତମେ ଘିଅ ପକେଇବି ପକେଇକି ନମସ୍କାର କରିବ। ଓಂ ଗଣନାତ୍ୱା ଗଣପତି ହ୍ୱାମେ ନିନାତ୍ୱା ନିଧିପତି ହ୍ୱାମେ ବସୁ ମମଃ ସ୍ୱାହା ଇଦଂ ଗଣପତୟେ। ଓಂ ଗଣନାତ୍ୱା ଗଣପତି ହ୍ୱାମେ ପ୍ରିୟନାତ୍ୱା ଦେବତି ହ୍ୱାମେ ବସୁ ମମଃ ସ୍ୱାହା ଇଦଂ ଗଣନାଥାୟ। ধর্মক্ষেত্রে কুরুক্ষেত্রে সময়ে রাজুৎসব মার্মঙ্গ পাণ্ডবাশ্চৈব কিরন্তু ততু সঞ্জয়। ওম নমো ভগবতে বাসুদেবায় স্বাহা ইদং বাসুদেবায় দুষ্টাসু স্বাহা ইদং কৃষ্ণায়। ওম ক্রীং কৃষ্ণায় গোবিন্দায় গোপীজন বল্লভায় স্বাহা ইদং জগন্নাথায়। ওম বিশ্বকর্মায় স্বাহা ইদং বিশ্বকর্মায়। ওম শিল্পীরাজায় স্বাহা ইদং শিল্পীরাজায়। ওম বৈশ্যানরায় স্বাহা ইদং বৈশ্যানরায়। ওম হব্যবাহনায় স্বাহা ইদং হব্যবাহনায়। ওম কমতেজায় স্বাহা ইদং কমতেজায়। ওম পিতায় স্বাহা।